हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य नवमं दिनम्। अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। पुनः पूर्वतनश्लोकादेव अनुवर्तनं भवति। पुनः अत्रापि कानिचन शङ्खनामानि उच्यन्ते। पुनः तान् शङ्खान् के पूरितवन्तः इत्यपि अत्र उच्यते। प्रथमः पदच्छेदः। अनन्तविजयं राजा कुन्तीपुत्रः युधिष्ठिरः नकुलः सहदेवः च सुघोषमणिपुष्पकौ। अनन्तविजयः सुघोषः मणिपुष्पकः। अत्र पुनः त्रयः शङ्खाः सन्ति। पुनः तान् शङ्खान् के वादितवन्तः? कुन्तिपुत्रः युधिष्ठिरः नकुलः सहदेवः त्रयः तान् शङ्खान् वादितवन्तः। अतः अत्र अन्वयः कथं भवति? दध्मौ इत्येतत् पुनः पूर्वतनश्लोकात् अत्र अनुवृत्यते। तत्र दध्मौ इति आसीत्। युधिष्ठिरः अनन्तविजयं दध्मौ। पुनः युधिष्ठिरशब्दस्य विशेषणं भवति राजा। पुनः इतोपि एकं विशेषणं कुन्तिपुत्रः। पुनः कुन्तिपुत्रशब्दं वयं जानीमः। कुन्त्याः पुत्रः इति षष्ठी तत्पुरुषः कुन्तिपुत्रः। पुनः युधिष्ठिरः इत्यत्र युधि स्थिरः इति युधिष्ठिरः। युद्धक्षेत्रे स्थिरः यः भवति सः युधिष्ठिरः इति अर्थः। अत्र पुनः सप्तमी तत्पुरुषे अलुक् समासः भवति, सः युधिष्ठिरः इति। पुनः अनन्तविजयम् इत्यत्र नास्ति कश्चन भेदः। अनन्तरं कुन्तिपुत्रः राजा युधिष्ठिरः अनन्तविजयं दध्मौ। पुनः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ दध्मतुः। अत्र दध्मौ इत्यस्य परिवर्तनं भवति, यतः अत्र कर्तृपदस्य द्विवचनत्वात् तत्र पुनः दध्मतुः इति प्रयोगः। पुनः अत्र सः नकुलः सुघोषं दध्मौ, सहदेवः मणिपुष्पकं दध्मौ इति तत्र पृथक् वाक्यं भवति। अत्र विशेषः न कोऽपि विद्यते वस्तुतः। अत्र कश्चन विशेषः अत्र राजा शब्दस्य कृते भवति। अत्र युधिष्ठिरः किमर्थं राजा इत्यनेन उच्यते इत्युक्ते तत्र पुनः युधिष्ठिरः इन्द्रप्रस्थस्य राजा आसीत् इति एकः भावः। अन्यत्र तु अग्रे युद्धात् परम् अयं राजा भविष्यति इत्यपि इत्यस्मिन् अर्थे अपि तत्र राजा शब्दः प्रयुक्तः। अत्र वस्तुतः पश्यामः चेत् पूर्वतनश्लोके दुर्योधनस्य राजशब्दप्रयोगः कृतः। तत्र वस्तुतः सः राजा नास्ति, परन्तु राजकार्यं सः करोति इत्यस्मिन् अर्थे तत्र राजा इति शब्दः प्रयुक्तः। अत्र तु युधिष्ठिरः वस्तुतः राजा आसीत् किञ्चित् कालं तत्र, अतः राजा शब्दः अत्र युज्यते इति केचन। पुनः अग्रे राजा भविष्यति, अतः सः राजा इति अत्र केचन वदन्ति। अतः पुनः अन्वयं पश्यामः चेत् अवगम्यते कुन्तिपुत्रः राजा युधिष्ठिरः अनन्तविजयं दध्मौ, नकुलः सहदेवश्च सुघोषमणिपुष्पकौ दध्मतुः इति श्लोकार्थः। Thank you for watching this video online. If you have any queries or feedback about this session or series, post them in the comment section below. If you like to join the live course, you can use the link given in the description to register for the course and ensure that you meet the prerequisites of the course. And if you like this video, please like and share this video with others. And dhanyawadaha vayam punaha milishyamah.